श्रीशुक उवाच एनं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं राजन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं यदिदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचित् विभातं क्वच तत्तिरोहितम् अविद्धदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नशो लोकेषु पालेषु च सर्वहेतुषु नमस्तदासीत् गहनं गभीरं यस्तस्य पारे विराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टत दुरप्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूतासु हृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यां सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाययोक्ताय सदा भाषाय ते नमः नमो नमस्ते किलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदुष्मपाय तच्छोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागमस्वयं प्रकाशाय नमस्करोमि मातृप्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोदयाय
स्वांशेन सर्वतनुवृन्मनसि प्रतीत प्रत्यदृशे भगवते बृहते नमस्ते। आत्मात्मजातगृहवित्तजनेषु सक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय। धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराद्यपि देहमव्ययं करोतु मेदप्रदयो विमोचनम्। एकान्तिनो यस्य न कञ्चनार्थवाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः। तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्व्या च कल्या कृताः। यथार्चिषोगने सवितुर्गभस्तयो निर्यान्ति संज्ञान्तसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनःहानि शरीरसर्गा। सवेन देवासुरमर्त्यतेर्यं स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणकर्म न सन्न चासन् निषेधशेषो जयतादशेषः। जिजीविषेनाहमिहामुया किम् मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लव स्वस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसं विश्वात्मानं जं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तन्नतोऽस्म्यहम्। ॐ नमस्तुभ्यमस्सभ्यवेगशक्तित्रयायाखिलधीगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मनि। नायं वेदस्वमात्मानं यच्छक्त्या हन्दिया हतम् तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। एवं गजेन्द्रमुपवर्णितनिर्विशेषम् ब्रह्मादयो विविधलिङ्गभेदाभिमाना नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासितः। तन्तद्वदार्थमुपलभ्य जगन्निवास स्तोत्रं निशम्य विविधैः सह संस्तुवद्भिः।